श्रीमद्भागवत महापुराणम् द्वितीय स्कन्धः अथ सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोऽद्यतः क्षितितलो धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयीमनन्तः उपागतमादिदैत्यन् तन्दं त्रयाद्रिमिव वज्रधरो दरार। जातो रुचेरजनयत् सुयमासु यज्ञ आकूतिसूनुर्मरानतदक्षिणायां लोकत्रयस्य महतीमहरद्यदार्तिं स्वायम्भुवेन मनुना हरिरित्यनूकतः। यज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे ययात्मशमलं गुणसङ्गपङ्कमस्मिन् विधूय कपिलस्य गतिं प्रपेदे। अत्रेरपत्यमविकाङ्क्षताः तुष्टो दत्तो मया हमिति यद् भगवान् स दत्तः। यत्पादपङ्कजपरागपवित्रदेहा योगर्धिमा पुरुभैं यदुहैहयाद्याः। तप्तन्तपो विविधलोकशिश्रुक्षया मे आदौ सनास्वतपसः स चतुस्सनोऽभूत्। प्राकल्पसम्प्लवविनिष्टमिहात्मतत्त्वं सम्यग् जगादमुनयो यदचक्षतात्मन्। धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यान् नारायणो नर इति स्वतपः प्रभावः। दृष्ट्वात्मनो भगवतो नियमावलोपन् देवस्त्वनङ्गपृतना घटितुं न शेकुः। कामन्दहन्ति कृतिनो ननु रोषदृष्ट्या रोषन्दहन्तमुदते न दहन्त्यसह्यम्। सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथन्न पुनरस्य मनश्रयेत। विद्धस्सपत्न्युदिपत्रिभिरन्ति राज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि। तस्मादाध्रुवगतिं गृणते प्रसन्नो दिव्या सुवन्ति मुनयो यदुपर्यधस्तात्। यद्वेनमुत्पथगतं द्विजवाक्यवज्र विप्लुष्टपौरुषभक्तं निरये पतन्तं। त्रात्वार्थितो जगति पुत्रपदञ्चलेभे दुग्धावसूनि वसुधा सकलान्येन। नाभेरसा वृषभा ससुदेवि सूनुर् यो वै चचार समदृग् जडयोगचर्यां। यत्पारमहंस्य ऋषयः पदमामनन्ति स्वस्थः प्रशान्तकरणः परिमुक्तसङ्गः। सत्रेवमास भगवान् हयशीरशाथो साक्षात् स यज्ञपुरुषस्तपनीर्यवर्णः। छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवरुषतीश्वसतोऽस्य नस्तः।
मत्स्यो युगान्तसमये मनुनोपलब्धः क्षौणीमयो निखिलजीवनिकायकेतः विस्रंसितानुर्भये सलिले मुखान्मे आदाय तत्र विजहार हवेदमार्गान् क्षीरोदधावमरदा नवयूथपाना मुन्मत्नताममृतलब्धयादिदेवः पृष्ठेन कच्छपवपुर्विदधारगोत्रन् निद्राक्षणोद्रिपरिवर्तकषाणकण्डुः त्रैविष्टपोरुभयया सनसिंहरूप कृत्वा भ्रमद्भ्रुकुटिदंशकरालवक्त्रम् दैत्येन्द्रमाशुकदया विपतन्तमारा दूरौ निपात्य विदधारनखैः स्फुरन्तम् अन्तःसरस्युर्बलेन परे गृहीतो ग्राहेण यूथपरिरं भुजहस्त आर्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थश्रवश्रवणमङ्गल नामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेय चक्रायुधः पदगराजभुजाधिरूढः चक्रेण नक्रवदनौ विनिपाट्य तस्मात् धस्ते प्रगृह्य भगवान् कृपयोजहार ज्यायान् गुणैरवरजोऽप्यदिते सुदानाल् लोकान् विचक्रमैमान् यथाधियज्ञः श्मावामनेन जगृहे त्रिपदच्छलेन याच्यामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक् क्रमपादशौच मापशिखा धृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतभृतेन चिकीर्षदन्य दात्मानमङ्गशिरसा हरये भीमेने तुभ्यं च नारदवृषं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगं ज्ञानं च भागवतमात्मसतत्त्वदीपं यद्वासुदेव शरणा विदुरं च सैव चक्रं च दिक्ष्वविहितं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु नराजसुदमौ व्यदधात् स्वकीर्तिं सत्ये त्रिपृष्ठ उशतीं प्रथयंश्चरित्रे धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर् नाम्ना नृणां पुरुरुजां रुजाशु हन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुशास्त्यवतीर्य लोके शत्रं क्षयाय विधिनोपभृतुं महात्मा ब्रह्मदृगुज्झितपथन् नरकार्तिलिप्सु उद्धन्त्यसाववनिकण्टकमुग्रवीर्यस्त्रिसप्तकृत्व उरधार परश्वधेन अस्मत्प्रसादसुमुख कलया कलेश इक्ष्वाकुवंशावतीर्य गुरो निदेशे
तिष्ठन्वनं सदयितानुजाविशेष यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मा अदादुदरिधिरूढवयाङ्गवेपो मार्गं सपद्यर्पुरं हरवद्दिधक्षोः दूरे सुरिन् मथितरोषसुषोणदुष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्तैर्विडम्बितककुब्जुषऊढहासं सद्यो सुभिः सह विनेष्यति दारहर्तुर्विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमे सुरे करवरूथ विमर्दिताया क्लेशव्ययाय कलयासितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणैर्यदुलूकिकायात् त्रैमासिकस्य च पलाशकटोपवृत्तः यद्रिङ्गतान्तर्गतेन दिवि स्पृशोर्वा उन्मूलनन्त्वित रथार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून् विशतो यपीतान् पालान् स्वजीव यदयुनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्व मुच्चाटयिष्यदुरगं विहरन् हृदिन्याम् तत्कर्म दिव्यमिव यन्निशि निश्शयानम् दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यति व्रजमतो वसितान्तकालन् नेत्रे पिधाय सबलोन्नधिगम्य वीर्यः गृह्णीत यदुपबन्धममुष्यमाता शुल्भं सुतस्य न तु तत्तदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनाः प्रतिबोधितासीत् नन्दैं च मोक्ष्यति भदाय वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मया सूनुना च अह्न्यापृतन् निशिशयानमतिश्रमेण लोकं वैकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रथियते व्रजविप्पलाय देवे बिभर्षति पशून् कृपयारिरक्षुः धर्तोच्छिलीन्द्रमिव सप्तदिनानि सप्त वर्षो महीन्द्रमनघैककरे सलीलम् क्रीडन् वने निशि निशाकररश्मिगौर्याम् रासोन्मुखः कलपदायतमूर्च्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हर्तुर्हरिष्यति शिरो धनदानुगस्य ये च प्रलम्ब खरदर्दुरकेश्यरिष्ट मल्लेवकं
मल्लेबकं सयवना कुजपौण्ड्रकाद्याः अन्ये च शाल्वकपिबल्वलदन्तवक्त्र सप्तोक्षम्बरविदूरथरुग्विमुख्याः ये वावृधे समितिशालिन्यात्तचापा काम्बोजमत्स्यकुरुकैकयसृञ्जयाध्याः यास्यन्त्यदर्शनमलं बलपार्थभीमव्याजाह्वयेन हरिणा निलयन् तदीयम् कालेन मीलितधिया मम कालेन मीलितधिया ममुष्य नृणां स्तोकायुषां स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं सहि सत्यवत्यां वेदद्रुमं वितपशो विभजिष्यति स्म देवद्विषान् निगमवर्त्मनि निष्ठितानां पूर्भिमयेन विहिताभिरदृश्यतुर्भिः लोकान् ज्ञतां मतिविभो हमति प्रलोभं वेषं विधाय बहुभाष्यत औपधर्म्यम् यर्यालयेष्वपि सतान्न हरे कथासु पाखण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वधा वषटिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषयो नवये प्रदेशात् स्थाने च धर्ममखमन् वमरावनीशाः अन्ते त्वधर्महरमन्युवशासुराद्या मायाविभूतय इमाः परुशक्तिभाजाः विष्णोर्नुवीर्यगणनां कतमोर्हतीह यः पार्थिवान्यपि कविर्विममे रजांसि च स्तम्भस्य स्वरहसा स्खलता त्रिपृष्ठैः यस्मात् त्रिसाम्यसदनात् दुर्कम्पयानम् नान्तं विदाम्यहममी मुनयो ग्रजास्ते मायाबलस्य पुरुषस्य कुतो परेये गायन् गुणान् दशशताननादिदेव शीर्षोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकं ते दुस्तरामतितरन्ति च देवमायान् नैषां ममाहमिति धीष्वशृगालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायान् यूयं भवश्च भगवानथ दैत्यवर्यः पत्नीमनोश्च च मनुश्च तदात्मजाश्च प्राचीनबर्हिररुभुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्दविविधेहगाधि रध्वम्बरीषसगरागयनाहुषाध्याः मान्धात्रलर्कशतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तरयो दिलीपः
सौभर्युक्तं कशिविदेवलपिप्पलाद सारस्वतोद्धवपराशरभूरिषेणाः येनेव विभीषण हनूमदुपेन्द्रदत्त पार्थार्तिशेण विदुरश्रुत देववर्याः ते वै विदन्त्यतितरन्ति च देवमायां स्त्रीशूद्रहूणशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षास्तिर्यग्जनाः अपि किमुश्रुतधारणाये शाश्वत प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद् विदुरजस्रसुखं विशोकं सद्र्यं नियम्य यतयो यमकर्तहेतं जहयुस्वराड्डिवनिपा खनित्रमिन्द्र सश्रेयसामपि विभुर्भगवान् युध्यतोऽस्य भावस्वभावभीतस्य सतः प्रसिद्धिः देहे स्वधातु विगमे नुविशीर्यमाणे योमेव तत्र पुरुषो न विशीर्यतेजः सोयन्ते भीतस्तात् भगवान् विश्वभावनः समासेन हरेर्नान्य धन्यस्मात् सरसच्च यत् इदं भागवतं नाम यन्मे भगवतोदितं संग्रहोऽयं विभूतीनां त्वमेतद् विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति संकल्पय वर्णयः मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति